వక్షస్థల నిత్యవాస రసికా తత్క్షాంతి సంవర్ధిని పద్మాలంకృత పాణి పల్లవయుగా यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तस्तधमाद्येषु वयग्स्यामपतयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेने शिरोमयो भूः या वा पृथिवी पयसा पयोभिः ऋतावरी यज्ञियेमा पुनीतां बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पापमानीरध्येति ऋषिभिः सम्भृतगं रसं सत्वगं सपूतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः सम्भृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूतकं पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सहमा पुनातु सोमः स्वस्त्या वरुणः समीच्य यमो राजा अप्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ओम शांति शांति शांति।
ॐ श्रीगुरुभ्यो नमः हरिः ॐ तुभ्यम् इति आह षट् वै ऋतवः ऋतुषु एव वृष्टिं दधाति तस्मात् सर्वान् ऋतून् वर्षति यत् वषट् कुर्यादिति वषट् कुर्यात् यातयामेति यातायाम अस्य वषट्कार इति वषट्कारः स्यात् यत् न वषट् कुर्यादिति वषट् कुर्यात् रक्षागंसि यज्ञं हन्युः वट् इति आह परोक्षमिति परः अक्षम् एव वषट् करोति न अस्य यातयामेति यातायाम वषट्कार इति वषट्कारः भवति न यज्ञं रक्षागंसि धन्ति सुजात इति सुजातः ज्योतिषा सह इति अनुष्टुभेत्यनुस्तुभा उपेति नश्यति अनुष्टुभित्यनुस्तुप् सर्तानि छन्दागुंसि खलु वै अग्नेः प्रिया तनूः प्रियया एव एनं तनुवा परीति दधाति वेदुकः वासः भवति यः एवं वेद वारुणः वै अग्निः उपनद्ध इत्युपनद्धः उदिति उ तिष्ठ स्वध्वरेति सु अध्वर ऊर्ध्वः उ स्विति नः ऊतये इति सावित्रीभ्याम् उदिति तिष्ठति सवितृप्रसूत इति सवितृप्रसूतः एव अस्य ऊर्ध्वां वरुणमेनिमिति वरुणमेनिम् उदिति सृजति द्वाभ्याम् प्रतिष्ठित्य इति प्रतिष्ठित्य एषः जातः गर्भः असि रोदस्योः इति आह इमे इति वै रोदसी इति तयोः एषः गर्भः यत् अग्निः तस्मात् एवम् आह अग्ने चारुः विभृत इति विभृतः ओषधीषु इति आह यदा हि एतम् विभरन्तीति विभरन्ति अथ चारुतर इति चारुतरः भवति प्रेति मातृभ्य इति मातृभ्यः अधीति कनिक्रदत् गाः इति आह ओषधयः वै अस्य मातरः ताभ्यः एव एनं प्रेति च्यावयति स्थिरः भव वीड्वङ्ग इति वीडु अङ्गः इति गर्दभे एति साधयति समिति नश्यति एव एनम् एतया स्थेम्ने गर्दभेन समिति भरति योनिः वै गर्दभेन समिति भरति तस्मात् गर्दभः पशूनां भारभारितम इति भारभारितमः गर्दभेन समिति भरति तस्मात् गर्दभः अपीति अनालेश इत्यनालेशे अतीति अन्यान् पशून् मेद्यति अन्नं हि एनेन अर्कं संभरन्तीति संभरन्ति गर्दभेन समिति भरति तस्मात् गर्दभः विरेता इति द्विरेताः सन् कनिष्ठं पशूनां प्रेति जायते अग्निः हि अस्या योनिं निर्दहतीति निदहति प्रजास्विति प्राजासु वै एषः एतरिः आरूढ इत्यारूढः सः ईश्वरः प्रजा इति प्राजाः शुचा प्रदः इति प्रादः शिवः भव प्रजाभ्य इति प्राजाभ्यः एव एनं शमयति शिवः भव प्रजाभ्य इति प्राजाभ्यः इति आह प्रजाभ्य इति प्राजाभ्यः एव एनं शमयति मानुषेभ्यः त्वम् अंगिरः इति आह मानव्यः हि प्रजा इति प्राजाः मा द्यावा पृथिवी इति द्यावा पृथिवी अभीति शुशुचः मा अन्तरिक्षं मा वनस्पतीन् इति आह एभ्यः एव एनं लोकेभ्यः शमयति प्रेति एतु वाजी कनिक्रदत् इति आह वाजी हि एषः नानदत् रासभः पत्वा इति आह रासभः इति हि एतं ऋषयः अवदन् भरन् अग्निं पुरीष्यम् इति आह अग्निं हि एषः भरति मा पादि आयुषः पुरा इति आह
आयुः एव अस्मिन् दधाति तस्मात् गर्दभः सर्वम् आयुः एति तस्मात् गर्दभे पुरा आयुषः प्रमीत इति प्रमीते बिभ्यति वृषा अग्निं वृषणं भरन् इति आह वृषा हि एषः वृषा अग्निः अपां गर्भं समुद्रियम् इति आह अपां हि एषः गर्भः यत् अग्निः अग्ने एति याहि वीतये इति वै इमौ लोकौ वीति ऐताम् अग्ने एति याहि वीतये इति यत् आह अनयोः लोकयोः वीत्या इति वी इत्यै प्रच्युत इति प्रच्युतः वै एषः आयतनादित्या आयतनात् अगतः प्रतिष्ठामिति प्रतिष्ठा सः एतरिः अध्वर्युं च यजमानं च ध्यायति ऋतं सत्यम् इति आह इयं वै ऋतम् असौ सत्यम् अनयोः एव एनं प्रतीति स्थापयति न आर्तिम् एति ऋच्छति अध्वर्युः न यजमानः वरुणः वै एषः यजमानम् अभि एति एति यत् अग्निः उपनद्ध इत्युपनद्धः ओषधयः प्रतीति गृह्णीत अग्निम् एतम् इति आह शान्त्यै व्यस्यन्निति वि अस्यन् विश्वा आह अमतीः अरातीः इति आह रक्षसाम् अपहत्या इत्यपहत्यै निषीदन्निति निषीदन् नः अपेति दुर्मतिमिति दुःमतिं हनत् इति आह प्रतिष्ठित्या इति प्रतिष्ठित्यै ओषधयः प्रतीति मोदध्वम् एनम् इति आह ओषधयः वै अग्नेः भागधेयमिति भागधेयम् ताभिः एव एनम् समिति अर्धयति पुष्पावतीरिति पुष्पावतीः सुपिप्पला इति सुपिप्पलाः इति आह तस्मात् ओषधयः फलं गृह्णन्ति अयं वः गर्भः ऋत्वियः प्रत्नं सधस्थमिति सधास्थम् एति असदत् इति आह याभ्यः एव एनं श्यावयतीति प्राश्यावयति तासु एव एनं प्रतीति स्थापयति द्वाभ्याम् उपावहरतीत्युप अवहरति प्रतिष्ठित्या इति प्रतिष्ठित्यै वारुणः वै अग्निः उपनद्ध इत्युपनद्धः वीतिपाजसा इति वीतिस्रगं सयति सवितृप्रसूत इति सवितृप्रसूतः एव अस्या विशूचीं वरुणमेनिमिति वरुणमेनिं वीति सृजति अपः उपेति सृजति आपः वै शान्ताः शान्ताभिः एव अस्या शुचं शमयति तिसृभिरिति तिसृभिः उपेति सृजति त्रिवृदिति त्रिवृत् वै अग्निः यावान् एव अग्निः तस्या शुचं शमयति मित्रः सगं सृज्येति संसृज्य पृथिवीम् इति आह मित्रः वै शिवः देवानां तेन एव एनं समिति सृजति शान्त्यै यत् ग्राम्याणां पात्राणां कपालैः सगं सृजेदिति संसृजेत् ग्राम्याणि पात्राणि शुचा अर्पयेत् अर्मकपालैरित्यर्मकपालैः समिति सृजति एतानि वै अनुपजीवनीयानीत्यनुपजीवनीयानि तानि एव शुचा अर्पयति शर्कराभिः समिति सृजति धृत्यै अथो इति शन्त्वायेति शन्त्वाय अजलोमैरित्यजलोमैः समिति सृजति एषा वै अग्नेः प्रिया तनूः यत् अजा प्रियया एव एनं तनुवा समिति सृजति अथो इति तेजसा कृष्णाजिनस्येति कृष्णा अजिनस्य लोमभिरिति लोमभिः समिति सृजति यज्ञः वै कृष्णाजिनमिति कृष्णा अजिनं यज्ञेन एव यज्ञं समिति सृजति रुद्राः संभृत्येति संभृत्य पृथिवीम् इति आह एताः वै
एतं देवता आह अग्रे समिति अभरन् ताभिः एव एनं समिति भरति मखस्य शिरः असि इति आह यज्ञः वै मखः तस्य एतत् शिरः यत् उखा तस्मात् एवम् आह यज्ञस्य पदे इति स्थः इति आह यज्ञस्य हि एते इति पदे इति अथो इति प्रति यज्ञस्य पदे इति स्थः इति आह यज्ञस्य हि एते इति पदे इति अथो इति प्रतिष्ठित्य इति प्रतिस्थित्यै प्रेति अन्याभिः यच्छति अन्विति अन्यैः मन्त्रयते मिथुनत्वायेति मिथुनात्वाय त्र्युद्धमिति त्रि उद्धिं करोति त्रयः इमे लोकाः येषां लोकानाम् आप्यै छन्दोभिरिति छन्दः भिः करोति वीर्यं वै छन्दागंसि वीर्येण एव एनां करोति यजुषा बिलं करोति व्यावृत्या इति आवृत्यै यतीं करोति प्रजापतिनेति प्रजापतिना यज्ञमुखेनेति यज्ञमुखेन संमितामिति संमितां द्विस्तनामिति द्विस्तनां करोति द्यावा पृथिव्योरिति द्यावा पृथिव्योः दोहाय चतुस्तनामिति चतुः स्तनां करोति पशूनां दोहाय अष्टास्तनामित्यष्टास्तनां करोति छन्दसां दोहाय नव अश्निमिति नव अश्निम् अभिचरत इत्यभिचरतः कुर्यात् त्रिवृतमिति त्रिवृतम् एव वज्रं संभृत्येति संभृत्य भ्रातृव्याय प्रेति हरति स्तृत्यै कृत्वाय सा महीम् उखाम् इति नीति दधाति देवतासु एव एनां प्रतीति स्थापयति सरस्वत्या अग्रजक्पञ्जक्पाया उत्सादम् अश्वस्तु परोगो मृगस्त प्राजापत्या कृष्णग्रेव आग्नेयोरराटे पुरस्तात् सरस्वते मे षधस्ताद्धन्वाः आश्विनाधोरामो बाह्वो सोमावोष्णश्यामो नाभ्याज्ञसौर्ययामो श्वेतश्च कृष्णश्च पार्श्वयोः पाक्रौलो मशसग्धौ सख्योर्वायव्यश्वेत पुच्छ इन्द्राय स्वपस्याय वेगद्वैष्णवो वामनः रोहितो धूम्ररोहितः कर्कन्धो रोहितस्ते सौम्या बभ्रुरारुणबभ्रो शुकबभ्रोस्ते वारुणाः शितिरन्ध्रोऽन्यत शितिरन्ध्रः समन्दशितिरन्ध्रस्ते सावित्राशेति बाहुरन्यत शितिबाहुः समन्दशितिबाहुस्ते बार्हस्पत्याः प्रषते क्षुद्रप्रषते स्थूलप्रषते तामेत्रावरुण्याः शुद्धबालः सर्वशुद्धबालो मणिपालस्त अश्विनाः श्वेतश्चेताक्षो रुणस्ते रुद्राय पशुपतय कर्णाय माः अवलिप्ता रौद्रानभो रूपाः पार्जन्याः प्रश्नस्य रश्चन प्रश्नरोर्ध्वप्रश्नस्ते मारुताः फल्गोल्लोहितोर्नेपालक्षेताः सारस्वत्याः देहाकर्णशुण्ठाकर्णो अध्यालोहकर्णस्ते त्वाष्ट्राः कृष्णग्रे वसुधिकक्षोऽञ्जसग्धस्त ऐन्द्रोग्नाः कृष्णाञ्जरल्पाञ्जर्महाञ्जस्तवोषस्याः शिल्पा वैश्वदेव्यो रोहिण्यस्य वयो वाच विज्ञाता अदित्यै
सरोपाधात्रे वत्सदर्यो देवानां पत्नेभ्यः कृष्णग्रे वा आग्नेयाशितिभ्रवोपसो नाग् रोहिता रुद्राणां श्वेतावरोकिण आदित्यानान्नभोरूपापार्जन्याः उन्नतर्षभो वा मनस्त ऐन्द्रवैष्णवा उन्नतश्चेति बाहुश्चेति पृष्ठस्त ऐन्द्रबार्हस्पत्याः शुकरूपा वाजिना कल्माषा अग्निमारुता श्यामाः पौष्णाः एता ऐन्द्राग्नाद्य रूपा अग्ने सोमिया वामना नड्वाः आग्ना वैष्णवाः वशामेत्रावरुण्योऽन्यतयन्यो मैत्रियाः कृष्णग्रीवा आग्नेया बभ्रवः सौम्या श्वेता वायव्या अविज्ञाता अदित्यै सरोपाधात्र वत्सदर्यो देवानां पत्नेभ्यः कृष्णा भौमा धूम्रा आन्तरिक्षा बृहन्तो दिव्याः शबला वैद्युता सिद्धमास्तारकाः धूम्रान्वसन्ताया लभते श्वेतान् ग्रीष्माय कृष्णान् वर्षाभ्यो ऋणान् शरदे वृषदो हेमन्ताय पिशङ्गान् शिशिराय यवयोगायत्र्यै पञ्चावयस्त्रिष्टुभे दित्यवाहो जगत्यै देवत्सानुष्टुभे दुर्यवाह उष्णिः पष्ठवाहो विराज उक्षाणो बृहत्यार्षभा ककुभे अनड्वाह पङ्क्ते धेणवोते छन्दसे कृष्णग्रीवा आग्नेया बभ्रवः सौम्या श्वेता वायव्या अविज्ञाता अदित्यै सरोपाधात्रे वत्सदर्यो देवानां पत्नेभ्यः कृष्णग्रीवा आग्नेया कृष्णा भौमा धूम्रा आन्तरिक्षा बृहन्तो दिव्याः शबला वैद्युता सिद्धमास्तारकाः धूम्रान् वसन्ताया लभते श्वेतान् ग्रीष्माय कृष्णान् वर्षाभ्यो ऋणान् शरदे वृषदो हेमन्ताय पिशङ्गान् शिशिराय यवयोगायत्र्यै पञ्चावयस्त्रिष्टुभे दित्यवाहो जगत्यै त्रिवत्सानुष्टुभे दुर्यवाह उष्णिः पष्ठवाहो विराज उक्षाणो बृहत्यार्षभाः ककुभे अनड्वाह पङ्क्ते धेणवोते छन्दसे कृष्णग्रीवा आग्नेया बभ्रवः सौम्या ओपध्वस्ता सावित्रा वत्सदर्यः सारस्वत्य श्यामाः पौष्णाः कृष्णायो मारुता बाहुरूपा वैश्वदेवा वशाद्या वा पृथिवीयाः उक्ता सञ्चरा यथा ऐन्द्राग्नाः कृष्णा वारुणाः कृष्णायो मारुताः कायास्तो पराः अग्नयने गवद प्रथमजानालभद मरुद्धस्वान्तपणेभ्यः सभात्यान् मरुद्भ्यो गृहमेध्येभ्यो बष्केभान् मरुद्भ्यः क्रीलेभ्यः सज्ञा सृष्टान् मरुद्भ्यस्पदावद्भ्यो न सृष्टान् उक्ता सञ्चरा यथा ऐन्द्राग्नाः प्राशृङ्गामाहेन्द्रबाहुरूपा वैश्वकर्मणाः
धूम्रा बभ्रुणे काशाः पितॄणाज्ञ सोमावतां बभ्रवो धूम्रणे काशाः पितॄणां बारषदां कृष्णा बभ्रुणे काशाः पितॄणामग्निष्वात्तानां कृष्णा पृषन्तस्त्रय्यम्बकाः उक्ताः सञ्चरा एताशुणासेरीयाः श्वेता वायव्याः श्वेताः सौर्याः वसन्ताय कपिञ्जलनालभते ग्रीष्माय कलव्यङ्कान् वर्षाभ्यस्तित्रेञ्चरदे वर्तिकोः हेमन्ताय ककाराञ्जशेराय विककरान् समुद्राय शिशुपारानालभते पर्जन्याय मण्डूका नद्यो मत्स्यान् नेत्राय कुलेपयान् करोणाय नाक्रान् सोमाय हग्नसानालभते वायवे बलाकाः इन्द्राग्नेभ्यां कृञ्चान् मित्राय मद्गोन् वरुणाय चक्रभागान् अग्नय कुटरो नालभते वनस्पतिभ्य उलोगानग्ने शोभाभ्यां चाषान् अश्वेभ्यां मयूरान् मित्रावरुणाभ्यां कपोदान् सोमाय लबानालभते त्वष्ट्रे कौलिकान् गोषादेर्देवानां पत्नेभ्यः कुलिका देवजाभ्योऽग्नय गृहमादय पारुष्टान् अन्ये पारावदानालभते राम्ये जापोराः रात्रयो सन्ध्यभ्यो जतोः मासेभ्यो दात्यौहान् संवत्सराय महदस्वपर्णान् भूम्या गोनालभतेऽन्तरिक्षाय पाङ्क्रान् दिवेकषान् जिघ्वानाकुलान् बभ्रुगाणवान्तरदिशाभ्याः पशुभ्यरिष्यानालभते रुद्रेभ्योरुरोहण नित्येभ्योऽन्यङ्गोन् विश्वेभ्यो देवेभ्यः पृषतान् ताभ्येभ्यः कुलङ्गान् ईशानाय परस्पदालभते पुत्राय गौरान् परोणाय महिषान् बृहस्पतये कवयाञ्च स्पष्टपुष्णान् प्रजापतये पुरुषान् अश्विनालभते पादे पुषेन् चक्षुषे मशकान् श्रोत्राय भृङ्गाः प्रजापतये च वायवे जगो मृगो वरुणायारण्यो मेषो यमाय कृष्णो मनुष्यराजाय मर्कटाः शार्दूलाय रोहितृषभाय प्रभये मयोः प्राजापत्य उलोहलिप्नो मृषदग्नसस्ते भाद्र निशान्तोमिन्दान्नयि तलविङ्गो लोहिता हि पुष्करसादस्ते स्वास्यावाचे कृञ्चाः सोमाय गुलुङ्ग आरण्यो गोनगुलशखादे भोक्ता गोस्तामायोरिन्द्रस्य गौरविदः विद्वान्यङ्गः कटस्थेनो मध्ये प्रतिश्रुत्कायै चक्रभागः सौरे बलाकाशार्गश्रजयश्रयाण्डकस्ते नेत्रा सरस्वत्यै शारिः पुरुषवाग् स्वाविद्भौमे शार्दूलवृकः प्रदागो शार्दूलवृकप्रकल्पृदाः गुप्ते मन्यवे सरस्वते शुकः पुरुषवाग् सुपर्णः पार्जन्य आतिर्वाहसो दर्वे दाते वायवे बृहस्पतये वाचस्पतये पैङ्गराजो लज अन्तरिक्षः
सर्गोर्मध्यस्तेन देपतयेद्या वा पृथिवी यः कूर्मः पुरुषमृगश्चन्द्रमसो गोधाकालगादार्वा घाटस्ते वनस्पतेनाङ्ग्रगवागस्वामित्रो वातस्य क्रोमकारक्वलेपयस्ते गोपारस्य हृयैशल्यकः मण्डो गोमोषे कादित्यरस्ते सप्पनालोपाश आश्विनकृष्णारात्ये वृक्षा जतो सुशिलिकातयेतरजनानाञ्जः गावैष्णवे अन्यवापोर्धमासानामृष्यो मयोरस्वपर्णस्ते गन्धर्वाणामपमुद्रमासाङ्कश्यपः रोहित्वन् ऋणाचे गोलत्ते काते अप्सरसां मृत्यवे सितः वर्षाहोर्तो नामाघुक्कशो मान्थालस्ते पितॄणां बलाय जगरो वसोनां कपिञ्जलः कपोत उलोकशस्ते निररत्यै वरुणायारण्यमेषः श्वित्र आदित्यानामोष्टो घृणे वान्वार्ध्रेण सत्ते मत्या अरण्याय श्रमररुद्रः पयः कुटरुर्दात्यो हस्ते वाजिनां कामाय पिकः खड्गो वैश्वदेवश्वा कृष्णः कर्णो गर्धभत्तरकृस्ते रक्षस इन्द्राय सूकरः सिद्धो मारुतक्रकलसः पिप्पकाशकुनिस्ते शरव्यायै विश्वेषां देवानां प्रशतः शादं दद्भिरवगां दन्तमूलैर्मृदं वर्ष्वेत्ते दग्गष्ट्राभ्याज्ञ सरस्वत्या अग्रजिह्वञ्जिह्वाया उत्सादम् अवक्रन्दनतालुवाजग्रहणोऽभ्यामपास्येन वृषणमाण्डाभ्याम् आदित्यान् श्मश्रोभ्यः पन्थानां भ्रोभ्यां द्यावा पृथिवे वर्तोभ्यां विद्युतं कणेन गाभ्याम् शुक्लाय स्वाहा कृष्णाय स्वाहा वार्याणि वक्ष्माण्यवा या इक्षवो वार्याणि वक्ष्माणि पार्या इक्षवः पादं प्राणेनापानेन नासिक उपयाममधारेणोष्ठेन सदुत्तरेण प्रकाशेनान्तरमनोकाशेन बाह्यन्निवेक्ष्मं मूर्ध्रास्तनयत्वान्नर्बाधेन शनिं मस्तिष्केन विद्युतं कणेन गाभ्याम् कर्णाभ्याग्श्रोत्राभ्यां कर्णोत् जनेमाधरकण्ठेन पष्टोष्टकण्ठेन चित्तं मन्याभिः अदे दिग्गशीर्ष्टानिरदन्निर्जज्जल्येन शीर्ष्टा सङ्क्रोशैः प्राणान् रेष्मानग्स्तुपेन मशकाङ्कशैरेन्द्रज्ञस्पपासावहेन बृहस्पतिज्ञशकुनिसादेन कूर्मान् शफैराक्रमाणज्ञस्थोराभ्यामृक्षलाभिः कपिजलान् यवञ्जङ्घाभ्यामध्वानं बाहुभ्याञ्जाम्बेले नारण्यमग्निमतिरुभ्याम् पोषणं दोर्भ्यामश्विना अग्नसाभ्याग् रुद्रज्ञरोराभ्याम् अग्नः पक्षतिर्वायोर्निपक्षतिरिन्द्रस्य तृतीयापां चतुर्थे आदित्ये पञ्चमेन्द्राण्ये षष्ठे मरुदाग्ने सप्तमे बृहस्पतिरष्टमे अर्यम्नो नवमे द्वादशमेन्द्रस्य एकादशे वरुणस्य द्वादशे यमस्य त्रयोदशे इन्द्राग्न्याः पक्षते सरस्वत्यै निपक्षतिर्मित्रस्य तृतीया सोमस्य चतुर्थे
निररत्यै पञ्चम्यग्ने सोमयोष्ठे सर्पाणाग् सप्तमे विष्णोरष्टमे ओष्णानवमे त्वष्टुर्दशमेन्द्रस्यैकादशे वरुणस्य द्वादशी यम्यैत्रयोदशी यावाः पृथिव्योर्दक्षिणं पार्श्वं विश्वेषां देवानामुत्तरम् मरुताग्स्कन्धा विश्वेषां देवानां प्रथमा केकसा रुद्राणां द्वितीया आदित्यानां तृतीया वायो पुच्छमग्ने सोमयोर्भासदौ पृञ्चोष्णोनेभ्यामिन्द्र बृहस्पते पूर्वभ्यां मित्रावरुणा अलगाभ्यामाक्रमणगस्थोराभ्या बलङ्कुष्ठाभ्यां पोषणं वनिष्ठुनान् धाहेन् स्थोलगुदया सर्पान् गुदाभिर्विकृत आन्त्रैरपोवस्तिना वृषणमाण्डाभ्याम् वाजेनग्नशपेन प्रजाग्रतसा दाशान् पित्तेन प्रदरान् पायुना कोष्माञ्छागपिण्डैः इन्द्रस्य क्रोलोदित्ये वाजस्यं दिशां यत्र वोदित्ये भसते जीमोतान् हृदयोपशेनान्तरिक्षं पुरे तथा नभ उदर्येण चक्रवाकौ मतस्नाभ्यां दिवं वृक्काभ्यां प्लाशिभिः उपालान् प्लेन्हावल्मेकान् क्लोमभिर्ग्लौभिर्गुल्मान् हिराभिः स्रवन्तेः हृदान् कुक्षेभ्याज्ञसमुद्रमुदरेण वैश्वानरं भस्मना पिधृतिन्नाभ्या घृतज्ञरसेनापो योष्णामरेः चैर्विष्वद्भ्यः नेहारमो श्मनाशेनं वसया प्रश्वा अश्रभिः राधुने अप्रोदेकाभिरश्ना रक्षाज्ञासे चित्राण्यङ्गैर्नक्षत्राणि रूपेण पृथिवीं त्वचाजुम्बकाय स्वाहा हिरण्यगर्भस्मावर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदा धारपृथिवीन्द्यमुते माङ्गस्मै देवाय हविषा विधेमा यः प्राणतो निमिषतो माहित्वैकयिद्राजा जगतो बभूव ईशे अस्य द्विपदश्चतुष्पदः कस्मै निवाय हविषा विधेमा यस्य मे हिमवन्तो महित्वा यस्य समुद्रज्ञ रसया सहाहुः यस्य मा प्रदिशो यस्य बाहु कस्मै देवाय हविषा विधेमा य आत्मदा यस्य विश्व उपासते प्रशिषं यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेमा अनोः भद्राक्रतवो यन्तो विश्वतो दब्धासो अपारेतास उद्भिदाः देवानो यथा सदमिर्द्भिधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रासो मतर्जो यतां देवानाग्रातिरभिनो निवर्तताम् देवानाग्रसख्यमुपासेति मा वयं देवानायोः प्रतिरन्तो जीवसे तान् पूर्वयानि विदाहो महे वयं भगं मित्रमदितिं दक्षमसृधम् अर्यमणं वरुणज्ञ सोममश्विना सरस्वतेन स्वभगामयस्करत् तन्नो वातो मयो भुवातु भेषजन्तन् माता पृथिवे तत्पिताद्यौः तद्ग्रावाः न स्वामसुतो मयो भुवस्तदश्विना शृणुतं धिष्ण्या युवम्
तमीशानं जगतस्तस्थोषस्पतिं धियं जिन्वमवसे होमहे वयं पूषा नो यथा वेद सामसद्वृधे रक्षतापायुरधब्धस्वस्तये स्वस्ति न इन्द्रो वृद्धस्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु वृषदश्वा मरुतः पृष्णे मातरश्वभञ्यावो नो मिदथेषु जग्मयः अग्निजिह्वा मणवसोरचक्षसो विश्वे नो देवा अवसागमन्निः भद्रं कर्णेः विष्णुयाम देवा भद्रं पश्येमाक्षभर्यजत्राः स्थिरैरङ्गे स्तुष्टुवाग्सस्तनोभिर्यसेम देवहेतं यदायुः शतमिन्नु शरदो अन्ते देवा यत्र नश्चक्राजरसन्तनूनाम् पुत्रासो यत्र पितरो भवन्ति मानो मध्यारेर्षतायुर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जने त्वाम् मानो मित्रो वरुणो अर्यमायुरिन्द्रर्भुक्षा मरुतः परेक्षन् यद्वाजिनो देवजातस्य सप्ते प्रवक्ष्यामो विदथे वीर्याणि यन्नर्नजोरक्नसा प्रावृतस्य रात्यङ्ग्रभीतां मोक्षतो नयन्ति सुप्राङ्गजो मेम्यद्विश्वरोपयिन्द्रापोष्णो प्रियमप्येति पाथाः एषच्छागः पुरो अश्वेन वाजिना पोष्णो भागो नीयते विश्वदेव्यः अभिप्रियं यत्पुरोळाशमर्वतात्पट्टेदेनग् सौश्रवसाय जिन्वति यद्भविष्यमृदुषो देवयानन्तिर्मानुषाः पर्यश्वन्नयन्ति अत्रापोष्टः प्रथमो भागयेति यज्ञं देवेभ्यः प्रतिवेदयन्नजः होताध्वर्युरावय अग्निमिन्धोग्रावग्राभ उत षड्गस्तासु विप्रः तेन यज्ञेन स्वरङ्कृतेन स्विष्टेन वक्षणा आपृणध्वम् योपौरस्का उत ये योपवाहाश्च शालै ये अश्वयोपायतक्षति ये चार्पते पचनज्ञसम्भरन्त्युतो तेषामभिगोर्तिर्नयन्वत उपप्रागात् सुमन्मेधायि मन्म देवानामाशा वेतपृष्ठः अन्वेनं विप्राऋषयो मदन्ति देवानां पुष्टे च क्रमासु बन्धुम् यद्वाजिनोद्दामसुन्दानमर्वतो याशेर्षण्या रषडारज्जोरस्य यद्वाघास्य प्रभृतमासे तृणज्ञ सर्वाताते अपि देवेष्वस्तु यदश्वस्य क्रविशो मक्षिकाशयद्वास्वरौ स्वधीतौ रिप्तमस्ति यद्धस्तयोषमितुर्यन्नखेषु सर्वाताते अपि देवेष्वस्तु यदुवध्यमुदरस्यापवाति य आमस्य क्रविशो गन्धो अस्ति सुकृता तच्छमितारः कृण्वन्तु तमे भग् श्रुतपाकं पचन्तो यत्ते गात्रादग्निना पच्यमानादभिषोलन् निहतस्यावधावति मातद्भौम्यामाश्रेषन्मातृणेषु देवेभ्यस्तदुषद्भ्यो रातमस्तु
ये वाजिनं परिपश्यन्ति पक्वं ये माहुस्वरभिर्निर्हरति ये चार्वतोमाज्ञसभिक्षामुपासत उतो तेषामभिगोर्तिर्न इन्वतो यन्नेक्षणं माज्ञस्पचन्या उखाया पात्राणि योष्ण आसेचनानि ओष्मन्या पिधाना चरोणामङ्कास्वोणा परिभूष यश्वम् मात्वाग्न्यर्धनये धूमगन्धर्मोखा भ्राजन्त्यभिविक्तजघ्रेः इष्टं वेदमभिगोर्तं वशकृतं तं देवासः प्रति गृभ्रन्त्यश्वम् निक्रमणं निषदनं विवर्तनं यच्च पड्वेषमर्वतः यच्च पपो यच्चाघ्रासिं जघास सर्वाता ते अपि देवेष्वस्तु यदश्वायभास उपस्रणन्त्यधेवासंयाहिरण्यान्यस्मै सन्दानमर्वं तं पड्वेषं प्रिया देवेष्वायामयन्ते इमानुकं भुवनाशेषधामेन्द्रश्च विश्वे देवाः आदित्यैरिन्द्रः सगणो मरुद्भिरस्मभ्यं भेषजाकरुत् यज्ञं च नस्तन्वं च प्रजां चादित्यैरिन्द्र सहसेषधाति अग्ने त्वन्नो अन्ताम उत प्राता शिवो भववरुध्याः वसोरग्निर्वसोश्रवा अच्छा नक्षे द्यमत्तमग्निरयन्दाः तन्त्वा ज्येष्ठदे दिवसुम्नाय नो न मे महे सखिभ्यः अग्निश्च पृथिवी च सन्नाते ते मे सन्नामता मदो वायुश्चान्तरिक्षं च सन्नाते ते मे सन्नामता मद आदित्यश्च द्यौश्च सन्नाते ते मे सन्नामता मद आपश्च वरुणश्च सन्नाते ते मे सन्नामता मदः सप्त सज्ञसदो अष्टमे भूत साधने सकामां अध्वनस्वरसं ज्ञानमस्तु मे मुना यथेमां वाचं कल्याणे मा वदाने जनेभ्यः ब्रह्मराजन्याभ्याज्ञशूद्राय चार्याय च स्वाय चारणाय च प्रियो देवानां दक्षिणायै धातुरिह भूयासमयं मे कामः समृद्ध्यतामुप मादो नमतु बृहस्पते अतियदर्यो अर्हाद्यमध्यभातिक्रतो मज्जनेष यद्वेद यच्छव सरत प्रजा तदस्मास द्रवेण धेहि चित्रम् उपयामगृहेतोऽसि बृहस्पतये त्वेषते योनिर्बृहस्पतये त्वा इन्द्रगोमन्निहाय हि पिबासोमग्नशतक्रतो विद्यद्भिर्ग्रावभिः उपयामगृहेतोऽसीन्द्राय त्वा गोमादये गते योनिरिन्द्राय त्वा गोमादे तावनं वैश्वानरमृतस्य ज्योतिषस्पतिम् अजस्रं धर्ममेमहे वयामगृहेतोऽसि वैश्वानराय त्वेषते योनिर्वैश्वानराय त्वा वैश्वानरग्रह वामहृतस्य ज्योतिषस्पतिम् अजस्रं घर्ममेमहे वयामगृहेतोऽसि वैश्वानराय त्वेषते योनिर्वैश्वानराय त्वा वैश्वानरो न ऊतया प्रयातुपरावताः अग्निरुग्धेन वाहसा वयामगृहेतोऽसि वैश्वानराय त्वेषते योनिर्वैश्वानराय त्वा श्रेयो वसेय आयत्सम्भूतं भूतं
चित्राकेतप्रभानाभान् सम्भान् ज्योतिष्माद्यस्तेजस्वानाथमग्यस्तपन्नमितपन्न रोजनो रोजमान शोभन शोभमान कल्याणः శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని. కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. సూసకాల పేరంటాండ్లు శోభాన పాడరో సూసకాల పేరంటాండ్లు శోభాన పాడరో మోసపోక ఇట్టే ముహూర్తమడుగరో. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని.
ज्योतिषस्पतिम् अजस्रं घर्ममे महे उपयामग्रे दोषि वैश्वानराय त्वेषते योनिर्वैश्वानरायत्वा वैश्वानरो न ऊतय आप्रयादुपरावताः अग्निरुग्धे नवाहसा उपयामग्रे दोषि वैश्वानराय त्वेषते योनिर्वैश्वानरायत्वा वैश्वानरस्य सुमतोऽस्यामराजाहिकं भुवनानामभिश्रेः यतो जातो विश्वमिदं विचष्ट वैश्वानरो यदते सूर्येण उपयामग्रे दोषि वैश्वानराय त्वेषते योनिः वैश्वानरायत्वा मरुत्वा इन्द्रवृषभोरणाय पिबा सोममनुष्वधं मदाय आसिञ्जस्व जठरे मध्वा ऊर्म्यन्द्वग्ने राजासे प्रतिपत्सुतानाम् उपयामग्रे तोसेन्द्रायत्वा मरुत्वात एषते योनिरिन्द्रायत्वा मरुत्वाते महा इन्द्रो वज्रहस्तषोडशी शर्म यच्छतो हन्तो पाप्मानयोऽस्मान् वेष्टे उपयामग्रे तोसेन्द्रायत्वा षोडशिना येषते योनिरिन्द्रायत्वा षोडशिने अग्निर्षः पवमानः पाञ्चजन्यः पुरोहितः तमे महे महागयम् अनो वीरैरनो पुष्यास्मगोभिरन्वश्वैरनो सर्वेण पुष्टैः अनद्विपदानु चतुष्पदा वयं देवानो यज्ञमृदुधानयन्तु पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा।
ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। Oh